प्रदेशस्त्रस्त्वयाध्यक्षेण मृतनादयेमान्तरिक्षमरुगोपमस्तु मह्यं वादः पवताङ्गामे अस्मिन् मयि देवा द्रविणमाय दन्धां मय्याशीरस्तु मयि देवहूतिः देव्या होतारावनिषन्द पूर्वेरिष्टाश्चामतनुवासु वीराः मयानि हव्यागोज सत्या मनसो मे अस्तु नो मानिगाङ्गतमच्चनाहं विश्वे देवासो अधिबोधता मे षडर्वीरुणः कृणात विश्वे देवास इह वीरयध्वो स्महि प्रजया माधनो भिर्मारधामद्विषते सोमराजन् अग्निर्मन्यं प्रजनदन् पुरस्तादत्थो गोपा ध्येन सृजम्बोर यत्वा ॐ एकौ द्वे त्रीणि चत्वारि ॐ सप्तते अग्ने समिध सप्त जिह्वा सप्तऋषय सप्तधाम प्रियाणि सप्तहोत्रा पूर्णाहुति मुहूर्त सुमुहूर्त अस्तु ओम एकाच मे तिस्रश्च मे पञ्चच मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविगोधिश्च मे त्रयोविगोधिश्च मे पञ्चविगोधिश्च मे सप्तविगोधिश्च मे नवविगोधिश्च मे एकत्रिगोधश्च मे त्रयस्त्रिगोधश्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विगोधिश्च मे चतुर्विगोधिश्च मे अष्टाविगोधिश्च मे त्रिगोधश्च मे षट्त्रिगोधश्च मे चत्वारि गुंधश्च मे चतुश्चत्वारि गुंधश्च मे अष्टाचत्वारि गुंधश्च मे वादश्च प्रसवश्चाभिजश्च कृतश्च सुवश्च मोर्धाजव्यश्नियस्यान्यायनस्यान्यश्च भुवनश्च भुवनश्चाधिपतिश्च स्वाहा आदित्यात्मने श्रीरुद्राय इमानि नमः पूर्णाहुति मुहूर्तस्तुमुहूर्तकाले सूर्यादीनान्नपानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु ूयते कृतस्य वा एन मेषा धारामुष्मिन् लोके पिन्वमानोपतिष्ठत आद्येन ज्योति तेजो वा आद्यन्ते ज्योमसोर्धारा तेजसैवास्मे तेजो वरुन्धे अधो कामा वैव सोद्धारा कामानेव वरुन्धे ॐ देवस्य गृहे गृहे देवस्य देवस्य गृहे गृहे मुनयो मुनयो गृहे गृहे मुनयः मुनयो वसन्ति वसन्ति मुनयो मुनयो वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां गवयः कवयो देवानां देवानां गवयः कवय पार्थिवास पार्थिवास कवय कवय पार्थिवास पार्थिवास इति पार्थिवास देवा इदमिदं देवा देवा इदो इदं मे मे इदमिदं मे मे सुमनस्य मानो मे मे सुमनस्य मानो दिवि दिवि सुमनस्य मानो दिवि दिवि देवा देवा दिवि दिवि देवाः देवावसवो वसवो देवा देवावसवः वसवो दीर्घम् दीर्घम् वसवो वसवो दीर्घम् दीर्घमायुरायुर्दीर्घम् दीर्घमायोः आयुरित्यायोः अग्निर्वसुचिर्भव आदित्याय वतेजो भव
विष्णुर्वश्रीमान्भव ब्रह्मायुरायुर्भव आयुरायुर्भव धान्यं धनं वशं बहुपुत्रलाभकौ शतसंवत्सरं दीर्घमायोः शतमानं भवति शतायुः पुरुषेन्द्रियायुषेन्द्रिये प्रतिष्ठति यजमानस्य सङ्कल्पितकार्य दिग्विजयोस्तु तथास्तु समस्त प्रजानेकानां मननद्वारा राष्ट्रपालन योग्यता सिद्धिरस्तु सर्वे आंध्रराष्ट्र प्रजानेक मनन सिद्धिरस्तु सर्वे कर्षकानां आदर्शाभिवृद्धिरस्तु सत्यास्सन्तु यजमानस्य कामाः स्वस्ति न इंद्रो वृद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शुंभवे शुंभवे नमो नमः शुंभवे तत शुंभवे नमो नमः शुंभवे जा शुंभवे तत शुंभवे शुंभवे तमजो भवे मजो भवे तत शुंभवे शुंभवे तमजो भवे शुंभवदिति शं भवे तमजो भवे मजो भवे तमजो भवे तमजो भवे तमजो भवे जा मजो भवे तमजो भवे मजो भवे च नमो नमश्च मजो भवे च नमः मजो भव इति मजः भवे च नमो नमश्च नमः शङ्कराय शङ्कराय नमश्च नमः शङ्कराय नमः शङ्कराय शङ्कराय नमो नमः शङ्कराय च शङ्कराय नमो नमः शङ्कराय च शङ्कराय तत शङ्कराय शङ्कराय तमजस्कराय मजस्कराय त शङ्कराय शङ्कराय तमजस्कराय शङ्कराजेति शङ्कराय च
मंधसा दिवाजी साधु मिया ददाजि उक्रं शर्मा महाय श्रवाउ वा सना इंद्राया यज्ञवाजी वरुणाया मरुद्भिया वरिवो वायुत परायि श्रवाउ वा वाजिश्वानि अर्या युम्नायिमा दुशानाम् शीशासन्ताः वनामः उपाम् स्तौ दारुत समसृजो विखानि वामर्ना आवान पद्वदानां आराम्नाः महान्ता आमि पर्वतं वियाद्वा सृजाद्धराः आवयद्धान् वानः
వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.